गणपती अथर्वशीर्ष. वक्रतुंड महाकाय सूर्यकोटी समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षवीर्यजत्रः स्थिरे अंगे तुष्टुवासस्तनूभिः व्यशमदेवहितं यदायुः. ॐ स्वस्ति न इन्द्र वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति न बृहस्पतिर्दधातु. ॐ शान्तिः शान्तिः शान्तिः. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपुरस्तात् अवदक्षिणात्तात् अवपश्चात्तात् अवत्रात्तात् अवचोर्ध्वत्तात् अवधरत्तात् सर्वतो मा पाहि पाहि समन्तात्. त्वं वाङ्मयस्तं चिन्मयस्तं आनन्दमयस्तं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगति तं तत्तो जायते सर्वजगति तं त्वयि लयमेषति सर्वजगति तं त्वयि प्रत्येति. त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मा भूर्भुवस्वरोम गणादिपूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण रुन्दम् एतत्तवं मनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचत्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सहितां सन्धि सैषा गणेशविद्या गणकृषि निश्रुतगायत्री छन्दगणपतिर्देवता. ॐ गणपते नमः. एकदन्ताय विद्महि वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशं कोशं धारिणं वृन्दं च वरदं हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टियादौ प्रकृते पुरुषात्मरम् एवं ध्यायन्ति यो नित्यं स योगी योगिनावर. नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः. फलश्रुति. एतदथर्वशीर्षोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेदथे स पञ्चमहापापात् प्रमुच्यते. सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयोजानो अपापो भवति सर्वत्राधियानो पविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति. इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्यासति स पापीया न भवति. सहस्रवर्तनात् यं काममधीते तं तमनेन साधयेत् अनेन गणपतिं भिषिञ्चति स वाग्मी भवति. चतुर्थ्या मनसृन् जपति स विद्यावान् भवति. इत्यथर्वणवाक्यं ब्रह्माद्यावरणमिद्यात् न बिभेति कदाचनेति. यो दुर्वाकुर्यजति स वैश्रणोपमो भवति. यो लाजर्यजति स यशोवान् भवति स मेधावान् भवति. यो मोदकसहस्रेण यजति स वञ्चितफलमवाप्नोति. यसाज्यसमिद्भिर्यजति स सर्वलभते स सर्वलभते. अष्टब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति. सूर्यग्रहे महानद्या प्रतिमासन्निधो वा जप्त्वा सिद्धमन्त्रो भवति. महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत्. ॐ शान्तिः शान्तिः शान्तिः.